नाम रामायण। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। शेषतल्पसुखनिद्रित राम, ब्रह्माद्यमरप्रार्थित राम। चण्डकिरणकुलमण्डन राम, श्रीमद्दशरथनन्दन राम। कौसल्यासुखवर्धन राम, विश्वामित्रप्रियधन राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। घोरताटकाघातक राम, मारीचादिनिपातक राम। कौशिकमखसंरक्षक राम, श्रीमदहल्योद्धारक राम। गौतममुनिसम्पूजित राम, सुरमुनिवरगणसंस्तुत राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। नाविकधावित मृदुपद राम, मिथिलापुरजनमोहक राम। विदेहमानसरञ्जक राम, त्र्यम्बककार्मुकभञ्जक राम। सीतार्पितवरमालिक राम, कृतवैवाहिककौतुक राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। भार्गवदर्पविनाशक राम, श्रीमदयोध्यापालक राम। अगणितगुणगणभूषित राम, अवनीतनया कामित राम। राकाचन्द्रसमानन राम, पितृवाक्याश्रितकानन राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। प्रियगुहविनिवेदितपद राम, तत्क्षालितनिजमृदुपद राम। भरद्वाजमुखानन्दक राम, चित्रकूटाद्रिनिकेतन राम। दशरथसन्ततचिन्तित राम, कैकेयीतनयार्थित राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। विरचित निज पितृकर्मक राम, भरतार्पित निज पादुक राम। दण्डकावन जन पावन राम, दुष्टविराधविनाशन राम। शरभङ्गसुतीक्ष्णार्चित राम, अगस्त्यानुग्रहवर्धित राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। गृध्राधिपसंसेवित राम, पञ्चवटीतटसुस्थित राम। शूर्पणखार्तिविधायक राम, खरदूषणमुखसूदक राम। सीताप्रियहरिणानुग राम, मारीचार्तिकृताशुग राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। विनष्टसीतान्वेषक राम, गृध्राधिपगतिदायक राम। शबरीदत्तफलाशन राम, कबन्धबाहुच्छेदन राम। हनुमत्सेवितनिजपद राम, नतसुग्रीवाभीष्टद राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम। गर्वितवालि संहारक राम, वानरदूत प्रेषक राम, हितकर लक्ष्मण संयुत राम, कपिवर संतत संस्मृत राम, तद्गति विघ्नध्वंसक राम, सीता प्राणाधारक राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, दुष्ट दशानन दूषित राम, शिष्ट हनुमद्भूषित राम, सीता वेदित कवन राम, कृत चूडामणि दर्शन राम, कपिवर वचनाश्वासित राम, रावण निधन प्रस्थित राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, वानर सैन्य समावृत राम, शोषित सरिदिशार्तित राम, विभीषणाभयदायक राम, पर्वत सेतु निबंधक राम, कुंभकर्ण शिरछेदक राम, राक्षस संघ विमर्दक राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, अहिमहि रावण चारण राम, संहृत दशमुख रावण राम, विधि भव मुख सुर संस्तुत राम, खस्थित दशरथ वीक्षित राम, सीता दर्शन मोदित राम, अभिषिक्त विभीषण नत राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, पुष्पकयानारोहण राम, भरद्वाजादिनिषेवण राम, भरत प्राण प्रियकर राम, साकेतपुरी भूषण राम, सकल स्वीय समानत राम, रत्नलसत्पीठास्थित राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, पट्टाभिषेकालंकृत राम, पार्थिवकुल सम्मानित राम, विभीषणार्पित रंगक राम, कीशकुलानुग्रह कर राम, सकल जीव संरक्षक राम, समस्त लोकाधारक राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, आगत मुनिगण संस्तुत राम, विश्रुत दशकंठोद्भव राम, सीतालिंगन निर्वृत राम, नीति सुरक्षित जनपद राम, विपिनात्याजित जनकज राम, कारित लवणासुरवध राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, स्वर्गत शंभुक संस्तुत राम, स्वतनय कुशलवनंदित राम, अश्वमेध क्रतुदीक्षित राम, कालावेदित सुरपद राम, आयोध्यक जन मुक्तिद राम, विधिमुख विबुधानंदक राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, तेजोमय निज रूपक राम, संसृति बंध विमोचक राम, धर्म स्थापन तत्पर राम, भक्ति परायण मुक्तिद राम, सर्वचराचर पालक राम, सर्वभवामय वारक राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, वैकुण्ठालय संस्थित राम, नित्यानन्दपदस्थित राम। राम राम जय राजा राम, राम राम जय सीता राम, राम राम जय राजा राम, राम राम जय सीता राम। शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, शुद्ध ब्रह्म परात्पर राम, कालात्मक परमेश्वर राम, कालात्मक परमेश्वर राम, कालात्मक परमेश्वर राम। राजाधिराज प्रभु रामचंद्र भगवान की जय।